जय गुरुजी। अथ श्री शिव महापुराणे तृतीयायां रुद्र संहिता अथ द्वितीयोऽध्यायः। नंदीश्वर उवाच। शृणुतात महेशस्य अवतारान् परमां प्रभु, सर्वकार्यकरो लोके सर्वस्य सुखदान् मुने। तस्य शम्भो परेशस्य मूर्त्यष्टकमयं जगत्, तस्मिन् व्याप्यस्थितं विश्वं सूत्रे मणिगणा इव। शर्वो भवस्तथा रुद्र उग्रो भीमः पशुपति, ईशानश्च महादेवो मूर्तयश्चाष्टविश्रुता। भूम्यम्भ्यो ग्रीमरुद्रव्योम क्षेत्रज्ञार्कनिशाकरा, अधिष्ठिताश्च शर्वार्धे अष्टरूपे शिवस्य दते चराचर विश्वं रूपं विश्वम्भरात्मकं। शङ्करस्य महेशस्य शास्त्रस्येवेति निश्चय, सञ्जीवनं समस्तस्य जगत् सलिलात्मकं। भव इत्युच्यते रूपं भवस्य परमात्मनः, बहिरन्तर्जगद्विश्वं बिभर्ति स्पन्दते स्वयम्। उग्र इत्युच्यते सद्रूपमुग्रस्य सत्प्रभो, सर्वावकाशदं सर्वव्यापकं गगनात्मकं। रूपं भीमस्य भीमाख्यं भूपवृन्दस्य मेदकं, सर्वात्मनामधिष्ठानं सर्वक्षेत्रनिवासकं। रूपं पशुपतेर्ज्ञेयं पशुपाशनिकृन्तनं, सन्दीपयज्जगत्सर्व दिवाकरसमाह्ययम्। ईशानाख्यं महेशस्य रूपं दिवि विसर्पति, आप्याययति यो विश्वं मृतांशुर्निशाकर। महादेवस्य तद्रूपं महादेवाह्ययं स्मृतम्, आत्मा तस्याष्टमं रूपं शिवस्य परमात्मनः। व्यापिकेतरमूर्तीनां विश्वं तस्मान् शिवात्मकम्। शाखा पुण्यति वृक्षस्य वृक्षमूलस्य सेचनात्, तदस्य वपुर्विश्वं पुष्यते च शिवार्चनात्। यथेह पुत्रपौत्रादे प्रीत्या प्रीतो भवेत् पिता, तथा विश्वस्वसप्रीत्या प्रीतो भवति शङ्कर। क्रियते यस्य कस्यापि देहिनो यदि निग्रह, अष्टमूर्तेरनिष्टं कृतमेव न संशय। अष्टमूर्त्यात्मना विश्वम् अधिष्ठाय स्थितं शिवम्, भजस्व सर्वभावेन रुद्रं परमकारणम्। इति प्रोक्ता स्वरूपास्ते विधिपुत्राष्टविश्रुता, सर्वोपकारनिरताः सेव्या श्रेष्यार्थिभिर्नरे। इति श्री शिव महापुराणे तृतीयायां शतरुद्रसंहितां शिवाष्टमूर्तिवर्णनं नाम द्वितीयोऽध्यायः। जय गुरुजी।